श्री द्वादश ज्योतिर्लिङ्गानि सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्काराममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशम् नागेशम् दारुकावने वाराणस्याम् तु दारु विश्वेशम् त्र्यम्बकम् गौतमीतटे हिमालये तु केदारम् घुष्मेशम् च शिवालये एतानि ज्योतिर्लिङ्गानि सायम् प्रातः नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेतस्य यस्य तुष्टो महेश्वराः इति द्वादश ज्योतिर्लिङ्गानि